शिवाय। ॐ शिवकवच स्तोत्रम्। विनियोगः। अस्य शिवकवचस्तोत्रं मन्त्रस्य ब्रह्मा ऋषिः, अनुष्टुप्छन्दः, श्रीसदाशिवरुद्रो देवता, ह्रीं क्लीं बीजं। श्रीसदाशिवप्रीत्यर्थे शिवकवचस्तोत्रजपे विनियोगः। ॐ नमः शिवाय। ध्यानं। वज्रदंष्ट्रं त्रिनयनं कालकण्ठमरिन्दमं सहस्रकरमत्युग्रं वन्दे शम्भुम् उमापतिम्। अथापरं सर्वपुराणगुह्यं निःशेषपापौघहरं पवित्रं जयप्रदं सर्वविपत्प्रमोचनं वक्ष्यामि शैवं कवचं हितायते। ऋषभ उवाच। नमस्कृत्यं महादेवं विश्वव्यापिनमीश्वरं वक्ष्ये शिवमयं वरमा सर्वरक्षाकरं नृणां। शुचौ देशे समासीनो यथावत् कल्पितासनः जितेन्द्रियो जितप्राणश्चिन्तयेच्छिवमव्ययम्। हृत्पुण्डरीकान्तसन्निविष्टं स्वतेजसा व्याप्तनभूवकाशम् अतीन्द्रियं सूक्ष्ममनन्तमाद्यं ध्यायेत्परानन्दमयं महेशम्। ध्यानावधूता अखिलकर्मबन्धः चिरं चिदानन्दनिमग्नचेताः षडक्षरन्याससमाहितात्मा शैवेन कुर्यात् कवचेन रक्षाम्। मां पातु देवोऽखिलदेवतात्मा संसारकूपे पतितं गभीरे। यन्नाम दिव्यं वरमन्त्रमूलं धुनोतु मे सर्वमघं हृदिस्थं। सर्वत्र मां रक्षतु विश्वमूर्ति ज्योतिर्मयानन्दघनश्चिदात्मा। आणोरणीयानुरुशक्तिरेकः स ईश्वरः पातु भयादशेषात्। यो भूस्वरूपेण बिभर्ति विश्वं पायात् स भूमेर्गिरिशोष्टमूर्तिः। योपां स्वरूपेण नृणां करोति सञ्जीवनं सोऽवतु मां जलेभ्यः। कल्पावसाने भुवनामि दग्ध्वा सर्वाणि यो नृत्यतु भूरिलीलः। सकालरुद्रोऽवतु मां दवाग्नेः वात्यादिभीतेरखिलाच्चतापात्। प्रदीप्तविद्युत्कनकावभासो विद्यावराभीतिकुठारपाणिः। चतुर्मुखस्तत्पुरुषस्त्रिनेत्रः प्राच्यां स्थितं रक्षतु मामजस्त्रम्। कुठारवेदाङ्कुशपाशशूल कपालढक्काक्षगुणान् दधानः। चतुर्मुखो नीलरुचिस्त्रिनेत्रः पायादघोरो दिशि दक्षिणास्यम्। कुन्देन्दुशङ्खस्फटिकावभासो वेदाक्षमाला वरदाभयाङ्कः। त्र्यक्षश्चतुर्वक्त्र उरुप्रभावः सद्योऽधिजातो वतु मां प्रतीच्याम्। वराक्षमालाभयटङ्कहस्तः सरोजकिञ्जल्पसमानवर्णः। त्रिलोचनश्चारुचतुर्मुखो मां पायादुदीच्यां दिशि वामदेवः। वेदाभयेष्टाङ्कुशपाशटङ्क कपालढक्काक्षकशूलपाणिः। सितद्युतिः पञ्चमुखोऽवतानम् आमेषान् ऊर्ध्वं परमप्रकाशः। मूर्धानमव्यानमम चन्द्रमौलिः भालं ममाव्यादघभालनेत्रः। नेत्रे ममाव्यादभगनेत्रहारी नासां सदा रक्षतु विश्वनाथः। पायाच्छ्रुतौ मे श्रुतिगीतकीर्तिः कपोलमव्यात् सततं कपाली। वक्त्रं सदा रक्षतु पञ्चवक्त्रो जिह्वां सदा रक्षतु वेदजिह्वः। कण्ठं गिरीशोऽवतु नीलकण्ठः पाणिद्वयं पातु पिनाकपाणिः। दोर्मूलमव्यानमम धर्मबाहुः वक्षः स्थलं दक्षमखान्तकोऽव्यात्। ममोदरं पातु गिरीन्द्रधन्वा मध्यं ममाव्यान्मदनान्तकारी। हेरम्बतातो मम पातु नाभिं पायात्कटीं धूर्जटिरीश्वरो मे। ऊरुद्वयं पातु कुबेरमित्रो जानुद्वयं मे जगदीश्वरोऽव्यात्। जङ्घायुगं पुङ्गवकेतुरव्यात् पादौ ममाव्यात् सुरवन्द्यपादः। महेश्वरः पातु दिनादिया मे मां मध्यया मे वतु वामदेवः। त्रिलोचनः पातु तृतीयया मे वृषध्वजः पातु दिनान्त्यया मे। पायान्निषादौ शशिशेखरो मां गङ्गाधरो रक्षतु मां निशीथे। गौरीपतिः पातु निशावसाने मृत्युञ्जयो रक्षतु सर्वकालम्। अन्तःस्थितं रक्षतु शङ्करो मां स्थाणुः सदा पातु बहिःस्थितं मां। तदन्तरे पातु पतिः पशूनां सदा शिवो रक्षतु मां समन्तात्। तिष्ठन्तमव्याद्भुवनैकनाथः पायाद्व्रजन्तं प्रमथाधिनाथः। वेदान्तवेद्योऽवतु मां निषण्णं मामव्ययः पातु शिवः शयानम्। मार्गेषु मां रक्षतु नीलकण्ठः शैलादिदुर्गेषु पुरत्रयारिः। अरण्यवासादिमहाप्रवासे पायान्मृगव्याध उदारशक्तिः। कल्पान्तकाटोपपटुप्रकोपस्फुटाट्टहासोच्चलिताण्डकोशः। घोरारिसेनार्णवदुर्निवार महाभयाद्रक्षतु वीरभद्रः। पत्यश्वमातङ्गरथावरूढः सहस्रलक्षायुतकोटिभीषणम्। अक्षौहिणीनां शतमाततायिनां छिन्द्यान्यम्रीडो घोरकुठारधारया। निहन्तु दस्यून् प्रलयानलार्चिः ज्वलस्त्रिशूलं त्रिपुरान्तकस्य। शार्दूलसिंहः क्षवृकादिहिंस्रान् सन्त्रासयत्वीशधनुः पिनाकः। दुःस्वप्न दुःशकुन दुर्गति दौर्मनस्य दुर्भिक्ष दुर्व्यसन दुःसह दुर्यशांसि। उत्पाततापविषभीतिमसद्ग्रहातिः व्याधींश्च नाशयतु मे जगताम् अधीशः। ऋषभ उवाच। इत्येतत् कवचं शैवम्। वरदं व्याहृतं मया सर्वबाधाप्रशमनं रहस्यं सर्वदेहिनां। यः सदा धारयेन्मर्त्यः शैवं कवचम् उत्तमम्। न तस्य जायते क्वापि भयं शम्भोरनुग्रहात्। क्षीणायुः प्राप्तमृत्युर्वा महारोगहतोऽपि वा सद्यः सुखमवाप्नोति दीर्घमायुश्च विन्दति। सर्वदारिद्र्यशमनं सौमङ्गल्यविवर्धनं यो धत्ते कवचं शैवं स देवैरपि पूज्यते। महापातकसङ्घातैः मुच्यते चोपपातकैः देहान्ते मुक्तिमाप्नोति शिववरमानुभावतः। त्वमपि श्रद्धया वत्स शैवं कवचम् उत्तमं धारयस्व मया दत्तं सद्यः श्रेयो ह्यवाप्स्यसि। सूत उवाच। इत्युक्त्वा ऋषभो योगी तस्मै पार्थिवसूनवे ददौ शङ्खं महारावं खड्गं चारिनिषूदनम्। पुनश्च भस्म सम्मन्त्र्य तदङ्गं परितोऽस्पृशत्। गजानां षट्सहस्रस्य त्रिगुणस्य बलं ददौ। भस्मप्रभावात् सम्प्राप्त बलैश्वर्यधृतिस्मृतिः। स राजपुत्रः शुशुभे शरदर्क इव श्रिया। तमाह प्राञ्जलिं भूयः स योगी नृपनन्दनम्। एष खड्गो मया दत्तः तपोमन्त्रानुभावितः। शितधारमिमं खड्गं यस्यै दर्शयसि स्फुटम्। स सद्यो म्रियते शत्रुः साक्षान्मृत्युरपि स्वयम्। अस्य शङ्खस्य निर्ह्लादं ये शृण्वन्ति तवाहितः। ते मूर्छिताः पतिष्यन्ति न्यस्तशस्त्राविचेतनाः। खड्गशङ्खाविमौ दिव्यौ परसैन्यविनाशनौ। आत्मसैन्यस्य पक्षाणां शौर्यतेजो विवर्धनौ। एतयोश्च प्रभावेण शैवेन कवचेन च त्रिषट्सहस्रनागानां बलेन महतापि च। भस्मधारणसामर्थ्यः अच्छत्रुसैन्यं विजेष्यसि। प्राप्य सिंहासनं पित्र्यं गोप्तासि पृथिवीमिमास्। इति भद्रायुषं सम्यगनुशास्य समातृकम्। ताभ्यां सम्पूजितः सोऽथ योगी स्वैरगतिर्ययौ। इति श्रीस्कन्दपुराणे ब्रह्मोत्तरखण्डे शिवकवचं समाप्तम्। ॐ नमः शिवाय।